गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः। अजामिलो नाम महिस्तुरः पुरा चरन् विभो धर्मपतान् गृहाश्रमी गुरोर्गिरा काणमेत्य दृष्टवान् सुदृष्टशीलां कुलटां मताकुलाम्। स्वदः प्रशान्तोऽपि तथा हृदाशयः स्वधर्ममुत्सृज्य दया समारमन् अधर्मकारी दशमी भवन् पुनः तदौ भवन्नामयुधे सुधेरदीम्। संमृत्युकाले यमराजकिङ्करान् भयङ्करां स्त्रीन् अभिलक्षयन् भिया पुरामणाक्पत्स्मृतिवासनापलात् जुहावनारायणनामकं सुदम्। दुराशयस्यापि तदात्मनिर्गत त्वदीयनामाक्षरमात्रवैभवात् पुरोऽभिवेदुर्भवदीयपार्षताः चतुर्भुजाः पीतपडामणोहराः। अमुं च सम्भास्य विकर्षतोपडान् विमुञ्चते द्यारुरुदुर्बलादमी निवारिदास्ते च भवज्जनैस्तदा तदीयपापं निखिलं न्यवेदयन्। भवन्तु पापानि कथं तु निष्कृते कृते विभो दण्डनमस्ति पण्डिताः न निष्कृतिः किं विदिता भवातृसाम् इति प्रभो त्वत्पुरुषा बभाषिरे। श्रुतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम् अनन्तसेवाद् निकृन्तति त्वयि इति प्रभो त्वत्पुरुषा बभाषिरे। अनेन भो जन्म सहस्रकोटिभिः कृतेषु पापेष्वविनिष्कृतिः कृता यदगृहीन्नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे। नृणामबुद्ध्याभिमुकुन्दकीर्तनं दहत्यकौकान्महिमास्य तातृसः यदाग्निरेदांसि यदौक्षतं कदान् इति प्रभो त्वत्पुरुषा बभाषिरे। इतीरिधैर्यां पटैरभाश्रिते भवत्पडानां सगनेधिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पतं प्राभिभवत्पटैरसौ। स्वकिङ्करा वेदनसङ्गितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यान् असिशिक्षदुच्चकैः सदेव वातालयनाद पाहि माम्। गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः।